நமஸ்காரம். லலிதா சஹஸ்ரநாம பாராயணம் நம்ம இப்போ செய்ய போகிறோம். பாராயணத்துக்கு முன்பு சொல்லக்கூடிய பூர்வ பீఠிகை, மத்தியமத்தில் லலிதா சஹஸ்ரநாம பாராயணம் முடிந்தவுடன் பலஸ்ருதியும் சேர்த்து பாராயணம் செய்ய வேண்டும். பூர்வ பீఠிகையில் லலிதா சஹஸ்ரநாம வைபவத்தை பற்றியும் பலஸ்ருதியில் அநேக விதமான பலன்களையும் சொல்கிறாள் பரதேவதை. ஆதலால் நம் எல்லோரும் இதை மூன்றும் சேர்ந்து பாராயணம் செய்ய வேண்டும். அகஸ்திய உவாச்ச அஸ்வானன மகாபுத்தே சர்வசாஸ்திர விசாரத கதிதம் லலிதா தேவ்யாச்சரிதம் பரமாத்புதம். பூர்வம் பிராதுர்பவோ மாதுஸ்ததः பட்டாபிஷேச்சனம் भण्डासुरवधश्चैव विस्तरेण त्वयोदितः वर्णितं श्रीपुरञ्चापि महाविभवविस्तरम् श्रीमत्पञ्चदशाक्षर्या महिमा वर्णितस्तथा षोढान्यासादयो न्यासा न्यासखण्डे समीरिताः अन्तर्यागक्रमश्चैव बहिर्यागक्रमस्तथा महायागक्रमश्चैव पूजाखण्डे प्रकीर्तिताः पुरश्चरणखण्डे तु जपलक्षणमीरितम् होमखण्डे त्वया प्रोक्ता होमद्रव्यविधिक्रमः चक्रराजस्य विद्याया श्रीदेव्या देशिकात्मनोः रहस्यखण्डे तादात्म्यं परस्परमुदीरितम् स्तोत्रखण्डे बहुविधा स्तुतयः परिकीर्तिताः मन्त्रिणी दण्डिनी देव्याः प्रोक्ते नाम सहस्रके न तु श्रीललिता देव्याः प्रोक्तं नाम सहस्रकम् तत्र मे संशयो जातो हयग्रीवदयानिधे किं वा त्वया विस्मृतं तत् ज्ञात्वा वा समुपेक्षितम् मम वा योग्यता नास्ति श्रोतुं नाम सहस्रकम् किमर्थं भवता नोक्तं तत्र मे कारणं वद। सूत उवाच इति पृष्टो हयग्रीवो मुनिना कुम्भजन्मना प्रहृष्टो वचनं प्राह तापसं कुम्भसम्भवम्। श्रीहयग्रीव उवाच लोपामुद्रापतेऽगस्त्य सावधानमनाशृणु नाम्नां सहस्रं यन्नोक्तं कारणं तद्वदामि ते रहस्यमिति मत्वाहं नोक्तवान् तेन चान्यथा पुनश्च पृच्छसे भक्त्या तस्मात् तत्ते वदाम्यहम् ब्रूयाच्छिष्याय भक्ताय रहस्यमपि देशिकः भवता न प्रदेयं स्यादभक्ताय कदाचन न शठाय न दुष्टाय नाविश्वासाय कर्हिचित् श्रीमातृभक्तियुक्ताय श्रीविद्याराजवेदिने उपासकाय शुद्धाय देयं नाम सहस्रकम्। यानि नाम सहस्राणि सद्यः सिद्धिप्रदानि वै तन्त्रेषु ललिता देव्यास्तेषु मुख्यमिदं मुने श्रीविद्यैव तु मन्त्राणां तत्र कादिर्यथा तथा पुराणां श्रीपुरमिव शक्तीनां ललिता यथा श्रीविद्योपासकानां च यथा देवः परः शिवः तथा नाम सहस्रेषु परमेतत्प्रकीर्तितम् यथास्य पठनाद्देवी प्रीयते ललिताम्बिका अन्यनामसहस्रस्य पाठान्न प्रीयते तथा श्रीमातुः प्रीयते तस्मादनिशं कीर्तयेदिदम् बिल्वपत्रैश्चक्रराजे योऽर्चयेल्ललिताम्बिकाम् पद्मैर्वा तुलसी पुष्पैर्येभिनामसहस्रकैः सद्यः प्रसादं कुरुते तस्य सिंहासनेश्वरी चक्राधिराजमभ्यर्च्य जप्त्वा पञ्चदशाक्षरीम्। जपान्ते कीर्तयन्नित्यम् इदं नाम सहस्रकम्। जपपूजाद्यशक्तश्चेत् पठेन्नाम सहस्रकम्। साङ्गार्चने साङ्गजपे यत्फलं तदवाप्नुयात्। उपासने स्तुतिरन्याः पठेदभ्युदयाय च। इदं नाम सहस्रं तु कीर्तयेन्नित्यकर्मकृत्। चक्रराजार्चनं देव्या जपो नाम्नाञ्च कीर्तनम्। भक्तस्य कृत्यमेतावदन्यदभ्युदयं विदुः। भक्तस्यावश्यकमिदं नाम साहस्रकीर्तनम्। तत्र हेतुं प्रवक्ष्यामि शृणु त्वं कुम्भसम्भव। पुरा श्रीललिता देवी भक्तानां हितकाम्यया वाग्देवी वशिनी मुख्याः समाहूयेदमब्रवीत्। वाग्देवता वशिन्याद्या शृणुध्वं वचनं मम। भवत्यो मत्प्रसादेन प्रोल्लसद्वाग्विभूतयः। मद्भक्तानां वाग्विभूतिप्रदाने विनियोजिताः। मच्चक्रस्य रहस्यज्ञा मम नाम परायणाः। मम स्तोत्रविधानाय तस्मादाज्ञापयामि वः। कुरुध्वमङ्कितं स्तोत्रं मम नाम सहस्रकैः। येन भक्तेन स्तुताया मे सद्यः प्रीतिपरा भवेत्। इत्याज्ञप्तास्ततो देव्या श्रीदेव्या ललिताम्बया रहस्यैर्नामभिर्दिव्यैश्चक्रुस्तोत्रमनुत्तमम्। रहस्यनाम साहस्रमिति तद्विश्रुतं परम्। ततः कदाचित् सदसि स्थित्वा सिंहासनेऽम्बिका स्वसेवावसरं प्रादात् सर्वेषां कुम्भसम्भव। सेवार्थमागतास्तत्र ब्रह्माणी ब्रह्मकोटयः लक्ष्मीनारायणानां च कोटयः समुपागताः। गौरीकोटिसमेतानां रुद्राणामपि कोटयः मन्त्रिणी दण्डिनी मुख्या सेवार्थं च समागताः। शक्तयो विविधाकारास्तासां सङ्ख्या न विद्यते। दिव्यौघामानवौघाश्च सिद्धौघाश्च समागताः। तत्र श्रीललिता देवी सर्वेषां दर्शनं ददौ। तेषु दृष्ट्वोपविष्टेषु स्वे स्वे स्थाने यथाक्रमम्। तत्र श्रीललिता देवी कटाक्षाक्षेपचोदिताः। उत्थाय वशिनी मुख्या बद्धाञ्जलिपुटास्तदा अस्तु वन्नाम साहस्रैः स्वकृतैर्ललिताम्बिकाम्। श्रुत्वा स्तवं प्रसन्ना भूल्ललिता परमेश्वरी। सर्वे ते विस्मयं जग्मुर्ये तत्र सदसि स्थिताः। ततः प्रोवाच ललिता सदस्यान् देवतागणान्। ममाज्ञयैव वाग्देवी चक्रे स्तोत्रमनुत्तमम्। अङ्कितं नामभिर्दिव्यैर्मम प्रीतिविधायकैः। तत्पठध्वं सदा यूयं स्तोत्रं मत्प्रीतिवृद्धये। प्रवर्तयध्वं भक्तेषु मम नाम सहस्रकम्। इदं नाम सहस्रं मे यो भक्तः पठते सकृत्। समे प्रियतमो ज्ञेयस्तस्मै कामान् ददाम्यहम्। श्रीचक्रे मां समभ्यर्च्य जप्त्वा पञ्चदशाक्षरीम्। पश्चान्नाम सहस्रं मे कीर्तयेन्मम तुष्टये। मामार्चयतु वा मा वा विद्यां जपतु वा न वा। कीर्तयेन्नाम साहस्रमिदं मत्प्रीतये सदा। मत्प्रीत्या सकलान् कामान् लभते नात्र संशयः। तस्मान्नाम सहस्रं मे कीर्तयध्वं सदादरात्। इति श्रीललितेशानी शास्ति देवान् सहानुगान्। तदाज्ञया तदारभ्य ब्रह्मविष्णुमहेश्वरः शक्तयो मन्त्रिणी मुख्या इदं नाम सहस्रकम् पठन्ति भक्त्या सततं ललिता परितुष्टये तस्मादवश्यं भक्तेन कीर्तनीयमिदं मुने। आवश्यकत्वे हेतुस्ते मया प्रोक्ता मुनीश्वर। इदानीं नाम साहस्रं वक्ष्यामि श्रद्धया शृणु। इति श्रीब्रह्माण्डपुराणे हयग्रीव अगस्त्यसंवादे श्रीललितासहस्रनाम पूर्वभागो नाम प्रथमोऽध्यायः।